इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः सागर पोखरेलः। आदौ मुख्यवार्ताः। अद्य प्रधानमन्त्री नरेन्द्र मोदी आकाशवाण्याः मन की बात इत्यस्मिन् कार्यक्रमे प्रोक्तवान् यत् सर्वैः जनैः अवश्यमेव कोविड सूच्यौषधं स्वीक्रियताम्। तेन प्रोक्तं यत् कोरोना महामारीं विरुध्य संघर्षे अस्माभिः औषधम् अपि सावधानता अपि अयं मन्त्रः अवश्यमेव स्मरितव्यः। श्रीमता मोदिना प्रोक्तं यत् गतवर्षे जनता कर्फ्यू इत्यवसरे जनैः अनुशासनस्य यत् उदाहरणं प्रस्तुतं तद् अद्वितीयम् आसीत्। प्रधानमन्त्रिणा मोदिना प्रोक्तं यत् कृषिक्षेत्रे नूतन अवसरसर्जनाय पारम्परिककृषिणा सह नवाचारपरिपालनम् आवश्यकम्। भारतेन अल्पे एव समये 6 कोटितोप्यधिकानि सूच्यौषधानि जनेभ्यः प्रदाय महत्वपूर्णा उपलब्धिः अर्जिता। देशे 7,62,000 अभिनव कोरोना प्रकरणानि अंकितानि। अभिनव प्रकरणेषु 80% 6 राज्येभ्यः सन्ति। केन्द्रशासित जम्मू कश्मीरे श्रीनगर अन्ताराष्ट्रिय वायुस्थानके रात्रिकालीन वायुसेवा अद्य आरभ्य समारप्स्यते। अपि च म्यांमारदेशे निशस्त्रजनान् उपरि सैन्यबलस्य हिंसावसरे शतसंख्यकाः निशस्त्रजनाः दिवंगताः। प्रियाः श्रोतारः, कोरोना महामारीं विरुध्य देशः ऐक्यभावनया युध्यते। भवन्तोऽपि अस्माभिः सह सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकुर्वन्तु। मुखावरकं सन्धारयन्तु, सामाजिकदूरतां परिपालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु। वार्ताः विस्तरेण। अद्य प्रधानमन्त्री नरेन्द्र मोदी आकाशवाण्याः मन की बात इत्यस्मिन् कार्यक्रमे स्वविचारान् प्रकटितवान्। सः उक्तवान् यत् अशेषे हि देशे कोविड सूच्यौषधाभियानं सुष्ठुरूपेण प्रवर्तते। अस्मिन् अभियाने सर्वैः जनैः अवश्यमेव कोविड सूच्यौषधं स्वीक्रियताम्। तेन प्रोक्तं यत् कोरोना महामारीं विरुध्य संघर्षे अस्माभिः औषधम् अपि सावधानता अपि अयं मन्त्रः अवश्यमेव स्मरितव्यः। श्रीमता मोदिना प्रोक्तं यत् गतवर्षे प्रथमवारं जनाः जनता कर्फ्यू इति शब्देन परिचितः जातः। तदवसरे जनैः अनुशासनस्य यत् अद्वितीयम् उदाहरणं प्रस्तुतं तद् भाविभिः वंशजैः अवश्यमेव गर्वितभावेन स्वीकरिष्यते। सममेव जनैः कोरोनायाः योद्धृन् प्रति यत् समादरं स्थालिकां ताडयित्वा करतलध्वनिभिः दीपोज्ज्वलैः च प्रदर्शितं तत् सर्वं कोरोना योद्धृणां कृते हृदयस्पर्शी अस्ति। प्रधानमन्त्री प्रोक्तवान् यत् महामार्याः काले कोरोना योद्धारः राष्ट्रस्य सर्वेषां नागरिकाणां सुरक्षां सुनिश्चितार्थं अनिशं निस्वार्थभावेन सेवां कृतवन्तः। अद्य मन की बात इत्यस्मिन् कार्यक्रमे प्रधानमन्त्रिणा स्वतन्त्रतायाः अमृतमहोत्सवस्य उपरि अपि चर्चा कृता। सः अवादीत् यत् अस्य कार्यक्रमस्य शुभारम्भं महात्मा गान्धिनः दाण्डीयात्रायाः आरम्भदिवसात् विहितः अस्ति। तेन संसूचितं यत् महोत्सवोऽयं 23-2000 अगस्तमासस्य 15 दिनांकं यावत् प्रवर्तयिष्यते। तेन निवेदितं यत् अस्मिन् अवसरे जनैः स्वतन्त्रतायाः केषाञ्चिदपि सैनिकानां संघर्षस्य वृत्तान्तं, कस्यचित् स्थानस्य इतिहासं, सांस्कृतिकं महत्त्वं वा प्रकाशे आनयितव्यम्। सः प्रोक्तवान् यत् अमृतमहोत्सवस्य अर्थः अस्ति यत् वयं नवीनाः संकल्पाः कुर्याम्, अपि च तान् आप्तुं स्वतन्त्रतायाः उपयोगं पूर्णनिष्ठया भावनया च कुर्याम्। प्रधानमन्त्री प्रावोचत् यत् सर्वैः समाजकल्याणाय राष्ट्रहिताय च अभिक्ष्णं कार्यं कुर्यात्। तेन प्रोक्तं यत् इमे संकल्पाः नागरिकाणां कर्तव्यानुसारेण अधिकारानुरूपेण च भवितव्याः। प्रधानमन्त्रिणा एतदपि प्रोक्तं यत् अस्य मासस्य सद्यः जातः महिलादिवसः अपि अतीव महत्वपूर्णः आसीत्। सः प्रोक्तवान् यत् भारतस्य नैकाः महिलाः पदकं विजितवत्यः। सः मिताली राज इत्यस्याः महिला क्रिकेट
क्रीडिकायाः अपि उल्लेखः कृतवान्। सः प्रावोचत् यत् दशकद्वयात् अपि अधिकसमयेभ्यः सा महिला क्रीडिका प्रेरयति। ध्यातव्यमस्ति यत् मिताली राज इत्यनया सद्यः एव 10,000 धावनांकः समधिगता। प्रधानमन्त्रिणा दिल्लीनगरे अनुवर्तमानायां लक्ष्यवेध विश्वचषक प्रतिस्पर्धायां भारतस्य श्रेष्ठं प्रदर्शनमपि प्रशंसितम्। प्रधानमन्त्रिणा जीवनस्य सर्वेष् क्षेत्रेष् आधुनिकतायाः उपरि बलमपि प्रदत्तम्। संस्कृतवार्तायाः संस्करणमिदं इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयं आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अपि च न्यूज ऑन एआईआर चलदूरभाषीयतन्त्रांशे अपि उपलब्धो भविष्यति। भारतेन अल्पे एव समये 6 कोटितोप्यधिकानि सूच्यौषधानि जनेभ्यः प्रदाय महत्वपूर्णा उपलब्धिः अर्जिता। समग्रेपि विश्वे भारतं सूच्यौषधवितरणप्रसंगे प्रथमं स्थानं संधत्ते। विगत 24 होरासु एव देशे 21,00,000+ कोरोनामहामार्याः सूच्यौषधी प्रदत्ता। एतदन्तराले देशे विगते अहोरात्रे 62,000+ कोरोना प्रकरणानि अंकितानि। अभिनव कोरोना प्रकरणेषु 80% महाराष्ट्र, पंजाब, छत्तीसगढ़, कर्नाटक, गुजरात, मध्यप्रदेश राज्येभ्यः सन्ति। विगत 24 होरासु 28,000+ जनाः स्वास्थ्यलाभं प्राप्तवन्तः। सम्प्रति देशस्य कोरोना स्वस्थतामानं 94.59% अस्ति। केन्द्रशासित जम्मूकश्मीरे श्रीनगर अन्ताराष्ट्रिय वायुस्थानके रात्रिकालीन वायुयान सेवा अद्य आरभ्य समारप्स्यते। श्रीनगरस्थ नागर विमानन महानिदेशकेन संतोष ठोके महोदयेन स्वीकृति प्रदानानन्तरं सूचितं यत् अनेन ग्रीष्मकाले विमानानां उड्डयन संख्यायां पर्याप्ता वृद्धि भविष्यति। म्यांमादेशे निशस्त्रजनान् उपरि सैन्यबलस्य हिंसावसरे शतसंख्यकाः निशस्त्रजनाः दिवंगताः। अमेरिका, ब्रिटेन, यूरोपीय संघादि 12 देशानां अधिकारिभिः घटनाम् अभिलक्ष्य भृशं निन्दितम्। घटनेयं सशस्त्रसेना दिवसस्य समायोजनावसरे प्रवृत्ता आसीत्। संयुक्तराष्ट्रशान्तिसैन्येभ्यः भारत विनिर्मित कोरोना महामार्याः प्रथममात्रायाः सूच्यौषधम् अद्य डेनमार्कदेशं प्राप्तम्। अवधेयास्पदमस्ति यत् 2,00,000 मात्रात्मकम् औषधं ह्यः भारतात् प्रेषितम् आसीत्। एतदभिलक्ष्य संयुक्तराष्ट्रशान्तिकार्यसम्बद्धेन उपमहासचिवेन ज्या पियरे लेक्रोविकेन भारतं प्रति आभारः प्रकटितः। भारतीय लक्ष्यभेद दलस्य पुरुष महिला वर्गाभ्याम् आईएसएसएफ विश्व चषक प्रतिस्पर्धायां स्वर्णपदकं लब्धम्। महिला वर्गेन कजाकिस्तान दलं पराजित्य अपि च पुरुष दलेन स्लोवाकिया दलं पराजित्य इदं लब्धम्। प्रत्येकमपि दले 3-3 क्रीडकाः सन्ति। अस्यां क्रीडायां भारतं शीर्षं स्थानं वर्तते। वार्तायाः अन्ते पुनरेकवारं मुख्यवार्ताः। अद्य प्रधानमन्त्री नरेन्द्रमोदी आकाशवाण्याः मन की बात इत्यस्मिन् कार्यक्रमे प्रोक्तवान् यत् सर्वैः जनैः अवश्यमेव कोविड सूच्यौषधं स्वीक्रियताम्। तेन प्रोक्तं यत् कोरोना महामारीं विरुध्य संघर्षे अस्माभिः औषधम् अपि सावधानता अपि अयं मन्त्रः अवश्यमेव स्मरितव्यः। श्रीमता मोदिना प्रोक्तं यत् गतवर्षे जनता कर्फ्यू इत्यवसरे जनैः अनुशासनस्य यत् उदाहरणं प्रस्तुतं तद् अद्वितीयम् आसीत्। प्रधानमन्त्रिणा मोदिना प्रोक्तं यत् कृषिक्षेत्रे नूतन अवसर सर्जनाय पारम्परिक कृषिणा सह नवाचार परिपालनम् आवश्यकम्। भारतेन अल्पे एव समये 6 कोटितोप्यधिकानि सूच्यौषधानि जनेभ्यः प्रदाय महत्वपूर्णा उपलब्धिः अर्जिता। देशे 67,62,000 अभिनव कोरोना प्रकरणानि अंकितानि। केन्द्रशासित जम्मू कश्मीरे श्रीनगर अन्ताराष्ट्रिय वायुस्थानके रात्रिकालीन वायुसेवा अद्य आरभ्य समारप्स्यते इति वार्ताः।